सुंदरकांडम अष्टपंचाश सर्गः 123 श्लोकम् ततः पुनर्दशक्रीव पुत्रमक्षं महाबलं बहुभिर्राक्षसैः सार्धं प्रेषयामास रावणः तं तु मन्दोदरीपुत्रं कुमारं रणपण्डितं शकसाकं समुद्ग्रान्तं पादयोश्च गृहीतवान् तमासीनं सदगुणं भ्रामयित्वा व्यपेशयं तमक्षम् आगतं भग्नं निशम्य सतचाननक तत इन्द्रजितं नाम द्वितीयं रावणसुतं व्याधिदेशसु संकृतो बलिनं युद्ध दुर्मतं तच्चाप्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टौ जशं रणे कृत्वा परं कर्षम् उपाकमं महतागी महाबाहुः प्रत्ययेन महाबलः प्रेषितो रावणेनैव सकवीरैर्मदोत्कटैः सोऽभिशक्यं हि मां भूत्वा स्वसैन्यं सावमर्दितं ब्राह्मणे अस्त्रेण स तु मां भ्राभट्नाचादिवेगितक रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा पाम् उपानयन् दृष्ट्वा सम्भाषितश्चाकं रावणेन दुरात्मना पृष्ठच्च लङ्कागमनं राक्षसानां च दम्भतं तत्सर्वं च मया तत्र शीतार्धमिति जल्पितं तस्यास्तु दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरषपुत्रो वानरो हनुमानकम् रामदूतं च मां विद्धि सुग्रीव सचिवं कविं शोकं दौत्येन रामस्य दत्सकासमिकागतक सुग्रीवश्च महादेज स त्वं कुशलम् अब्रवीत् धर्मार्थकामशकितं हितं पद्यम् उवाच च वशतो ऋष्यमूगे मे पर्वते विबलत्रिमे राघवो रणविघ्रान्तो मित्रत्वं समुमागतक तेन मे कथितं राजन् भार्या मे रक्षसा कृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च पदं प्रति तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि वालिना कृतराज्येन सुग्रीवेन सकप्रभुः चक्रे अग्निसाक्षिकं सख्यं राघव सकलक्ष्मणः तेन वालिनम् उद्घाट्य सरेनैकेन संयुगे वानराणां महाराजक कृतस प्लवतां भृगुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मनात्विक तेन प्रस्तापितस्तुभ्यं समीपं इह धर्मतः शिब्रमानीयतां सीता दीयतां राघवाय च यावन्न हरयो वीरा विदमन्ति बलं तव वानराणां प्रभावो हि न केन विदितः प्रभुपुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजत्वा आहेत्य अभिहितो मया मामैक्षत तदकृतः चक्षुषा पृथहन्निव तेन वद्योहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावम् अविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य प्रादा महामतिः तेन राजोषौ याचितो मम कारणात् नैवं राक्षसार्दूल यज्य तामेश निश्चयः राजशास्त्रव्यभेतो हि मार्गसंसेव्यते त्वया दूतवद्यानदृष्टा हि राजशास्त्रेषु राक्षसः दूतेत वेदितव्यं च यथार्थं हितवादिना सुमहद्यपरादेपि दूतस्यादुलविक्रम विरूपकरणं दृष्टं न वदोऽस्तीकशास्त्रतः विभीषणा नैव मुक्तो